मुंडकोपनिषत् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु तस्मै सहोवाच द्वे विद्ये वेदितव्ये इति अस्मयत् ब्रह्मविदो वदन्ति परा चैवापरा च यत्तत्तद्रेश्यमग्राह्य अगोत्रमवर्णमचक्षुः श्रोत्रं तदपाणिपादमित्यं विभुं सर्वगतं सुसूक्ष्मं तदव्ययं यद्भूतयोनिं परिपश्यन्ति धीराः यतोर्ननाभि सृजते गृह्णते च यथा पृथिव्यामोषधय सम्भवन्ति यथा सत पुरुषात् केशलोमानि तथाक्षरात् सम्भवतीह विश्वम् तपसा चीयते ब्रह्म ततो अन्नमभि जायते अन्नात् प्राणो मनः सत्यम् लोका कर्मसु चामृतम् सर्वज्ञ सर्वविद्यस्य ज्ञानमयं तपः तस्मादेतत् ब्रह्म नामरूपमन्नं च जायते तदेतत् सत्यं यथा सुधीतात् पावकात् विस्फुलिङ्गाः सहस्रशः प्रभवन्ते सरूपाः तथाक्षरात् विविधा सोम्या भावा प्रजायन्ते तत्र चैवापीयन्ति दिव्यो ह्यमूर्त पुरुषः स बाह्याभ्यन्तरो ह्यजः अप्राणो ह्यमनाशुभ्रो ह्यक्षरात् परतः परः एतस्माज्जायते प्राणो मनः सर्वेन्द्रियाणि च अम् वायुर्ज्योतिराप पृथिवी विश्वस्य धारिणी अग्निर्मूर्धा चक्षुषी चन्द्र सूर्यौ दिश श्रोत्रे वाग्विवृताश्च वेदाः वायु प्राणो हृदयम् विश्वमस्य पद्याम् पृथिवी ह्येष सर्वभूतान्तरात्मा तस्मादग्निसमिदो यस्य सूर्यः सोमात् पर्जन्य ओषधय पृथिव्याम् उमान् रेत सिञ्चति योषितायाम् बह्वी प्रजाः पुरुषात् सम्प्रसूताः तस्मात् रुचः सामयजूंषि दीक्षा यज्ञाश्च सर्वे क्रतवो दक्षिणाश्च संवत्सरश्च यजमानश्च लोका सोमो यत्र भवते यत्र सूर्यः तस्माच्च देवा बहुधा सम्प्रसूता साध्या मनुष्या पशवो वयांसि प्राणापानो व्रीहियवो तपश्च श्रद्धा सत्यं ब्रह्मचर्यं विधिश्च सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिषः समिदः सप्त होमाः सप्त इमे लोका येषु चरन्ति प्राणा गुहाशया निहिता सप्त सप्त अथ समुद्रा गिरयश्च सर्वे अस्मात् स्यन्दन्ते सिन्धव सर्वरूपाः अतश्च सर्वा ओषधयो रसश्च येनैष भूतैस्तिष्ठते ह्यन्तरात्मा पुरुषमेवेदं विश्वं कर्म तपो ब्रह्म परामृतम् एतद्यो वेद निहितं गुहायां सो अविद्या ग्रन्थिं विकिरतीह सोम्य
आविसन्निहितं गुहाचरं नाम महत्पदं मत्रैतत् समर्पितम् एजत् प्राणन्निमिषच्च यदेतज्जानत सदसद्वरेण्यं परं विज्ञानाद्यद्वरिष्ठं प्रजानाम् यदर्चिमद्यदणुव्योऽनुच यस्मिन् लोका निहिता लोकिनश्च तदेतदक्षरं ब्रह्म सप्राणस्तदुवं मनः तदेतत् सत्यं तदमृतं तद्वेदव्यं सोम्य विद्धि धनुर्गृहीत्वोपनिषदं महाश्रंशरं व्युपासा निशितं संदयित आयं यतत् भावगतेन चेतसा लक्ष्यम् तदेवाक्षरं सोम्य विद्धि प्रणवो तनुशरो हि आत्मा ब्रह्म तल्लक्ष्यमुच्यते अप्रमत्तेन वेदव्यं शरवत्तन्मयो भवेत् यस्मिन् द्यौ पृथिवी अन्तरिक्षमोत मनसः प्राणैश्च सर्वैः तमेवैकं जानत आत्मानमन्या वाचो विमुञ्चत अमृतस्येष सेतुः अरा इव रतनाभो संहता यत्र नाट्यः स एषो अन्तश्चरते बहुधा जायमानाः ओमित्येवं ध्यायत आत्मानं स्वस्ति वः पाराय तमसः परस्तात् यः सर्वज्ञः सर्वविद्यैश्च महिमा भुवि दिव्ये ब्रह्मपुरे ह्येष योम्यात्मा प्रतिष्ठितः मनोमय प्राण शरीर नेता प्रतिष्ठितो अन्ये हृदयं सन्निधाय तद्विज्ञानेन परिपश्यन्ति धीरा आनन्दरूपममृतं यद्विभाति विद्यते हृदय ग्रन्थिर्चिद्यते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे हिरण्मये परे कोशे विरजं ब्रह्म निष्कलम् तच्छुभ्रं ज्योतिषां ज्योते सद्यदात्मं विदो विदुः न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति ब्रह्मैवेदमृतं पुरस्ताद्ब्रह्म पश्चाद्ब्रह्म दक्षिणतच्चोत्तरेण अधश्चोर्ध्वं च प्रसृतं ब्रह्मैवेदं विश्वमिदं वरिष्ठम् सुपर्णा सयुजा सकाया समानं वृक्षं परिशस्व जाते तयोरन्य पिप्पलं स्वाद्वत्तनश्नरन्यो अभिजाकशीति समान वृक्षे पुरुषो निमग्नो अनीशया शोचति मुह्यमान दुष्टं यदा पश्यद्यन्यमीशमस्य महिमानमिति गीतशोकः यदा पश्य पश्यते रुक्मवर्णं कर्तारमीशं पुरुषं ब्रह्मयोनिं तदा विद्वान् पुण्यपापे विद्युय निरञ्जनः परमं साम्यमुपैति प्राणो ह्येष यः सर्वभूतैर्विभाति विजानन् विद्वान् भवते नातिवादि आत्मक्रीड आत्मरते क्रियावानेष ब्रह्मविदां वरिष्ठः सत्येन लभ्यस्तपसा ह्येष आत्मा सम्यग्ज्ञानेन ब्रह्मचर्येण नित्यम् अन्तःशरीरे ज्योतिर्मयो शुक्रोऽयं पश्यन्ति यतय क्षीणदोषाः सत्यमेव सत्यमेव जयते नानृतं सत्येन पन्ता विततो देवयानः
येन क्रमन्ति ऋषयो व्याप्तकामा यत्र सत्यस्य परमं निदानम् बृहच्च तद्दिव्यमचिन्त्य रूपम् सूक्ष्म च तत् सूक्ष्मतरं विभाति दूरात् सुदूरे तदिहान्ति के च पश्यत्स्विहैव निहितं गुहायां न चक्षुषा गृह्यते नापि वाचा नान्यैर्देवैस्तपसा कर्मणा वा ज्ञानप्रसादेन विशुद्धसत्त्वस्तदस्तुतं पश्यते निष्कलं ध्यायमानः शोनुरात्मा चेतसा वेदितव्यो यस्मिन् प्राण पञ्चदा संविवेश प्राणैश्चित्तं सर्वमूतं प्रजानाम् यस्मिन् विशुद्धे भवत्येष आत्मा यं यं लोकं मनसा संविपाति विशुद्धसत्त्वं कामयते यांश्च कामान् तं तं लोकं जयते तांश्च कामांस्तस्मादात्म सम्प्राप्यैनं ऋषयो ज्ञानतृप्ताः कृतात्मनो वीतरागाः प्रशान्ताः ते सर्वगुं सर्वत प्राप्य धीरा युक्तात्मान सर्वमेव विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगात्यतय शुद्धसत्त्वाः ते ब्रह्मलोकेषु परान्तकाले परामृता परिमुच्यन्ति सर्वे गता कला पञ्चदश प्रतिष्ठा देवाश्च सर्वे प्रतिदेवतासु कर्माणि विज्ञानमयश्च आत्मा परे व्यये सर्व एकी भवन्ति यथा नद्यस्यन्दमानाः समुद्रस्थम् गच्छन्ति नामरूपे विहाय तथा विद्वान् नामरूपात् विमुक्त परात्परं पुरुषमुपैति दिव्यम् स यो ह वै तत्परमं ब्रह्म वेद ब्रह्मैव भवति न स्यात् ब्रह्मविद्कुले भवति तरति शोकं तरति पाप्मानम् गुहाग्रन्थिभ्यो विमुक्तो अमृतो भवति विमुक्तो अमृतो भवति विमुक्तो अमृतो भवति।